अस्याः पुण्ये अवसरे मातृभूमेः कृते स्वात्मानं विसर्जयद्भ्यः सर्वेभ्यः वीरेभ्यः अस्मत्प्रणतिं विनिवेद्य वयम् अनुष्ठानमिदम् आरभामहे। अत्र उपस्थितेभ्यः महाराजेभ्यः, आचार्येभ्यः, गुरुभ्यः संवित् संस्कृतं पक्षतः हार्दिकं व्याप्ति। पुनश्च अत्र अस्माभिः सह वर्तमानेभ्यः सर्वाभ्यः छात्राभ्यः च स्वागतं व्याहरामः। ज्ञायते एव सर्वैः यत् अस्मत्सभायाम् अद्य शोभां वर्धन्तः सन्ति माननीयाः संस्कृतनवयः कुलपतयः के.बी. सुब्बरायुडु महाभागाः। तानपि प्रणतिपुरस्सरं स्वागतवचो विनिमयामि। यद्यपि स इदं मध्ये उपस्थिताः न सन्ति, ते 10:07 अत्र संयुक्ताः भविष्यन्ति। अलमधिकेन वयम् इदानीम् अनुष्ठानम् आरभेम। अस्मच्छास्त्रपरम्परानुसारं मङ्गलोद्घपुरस्सरम् अनुष्ठानस्य प्रारम्भः भवति। इतः हरियाणा संस्कृत विद्यापीठस्य सहायकाचार्यं शुभंकर सामंत महोदयम् अनुरुन्धे वेदपाठेन अस्माकम् अनुष्ठानस्य मङ्गलं विदधातु इति। शुभंकर महोदयः प्रार्थ्यते। श्रूयते वा? श्रूयते। आं श्रूयते। अत्र उपस्थिताः गुरुकल्पाः स्वामी वेदादत्त जपसिद्धानंद महोदयेभ्यः महाराजेभ्यः वेदादत्तानंद महाराजेभ्यः प्रणमादिकं विनिवेद्य अद्य आरभ्यते। ओम श्री गुरुभ्यो नमः। हरिः ओम। सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम शन्नो मित्रः वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि हरितं वदिष्यामि सत्यं वदिष्यामि तन्मावतु तदवक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शांति शांति शांति। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः हिरैरङ्गैः स्तुष्ट्वांस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। ओम नमो ब्रह्मणे नमो अस्मद्गणये नमः पृथिव्यै नमः औषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ओम शांति शांति शांति। ओम यश्चन्दसां वृषभो विश्वरूपः छन्दोभ्योऽध्यमृता सम्बभूव समीन्द्रो मेधया आस्तृणोतु। अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जुष्टामि मधुमत्तमा कर्णाभ्यां भूरि विप्रुवम्। ब्रह्मणः कोशोऽपि मेधया पिहितः श्रुतं मे गोपाय। ओम शांति शांति शांति। ओम मधुवातारुतायते मधुक्षरन्ति सिन्धवः
माधवेर्न सन्तोषधिरैः मधुनक्तमुतोषसि मधुमत्पार्थिवधुं रजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुंस्तु सूर्यः माधवे माधवीर्गावो भवन्तु नः। ॐ शान्ति शान्ति शान्तिः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। अथ मेधासूक्तम् ॐ यच्छन्दसां वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् बभूव त्वमेन्द्रो मेधया आकृणोतु अमृतस्य देवधारणो भूयातं शरीरं मे विकर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्याम्भूरिविस्पृवन् ब्रह्मणः कोशोऽपि मेधया पिहितः श्रुतं मे गोपाय। ॐ शान्ति शान्ति शान्तिः। ॐ मेधादेवी क्षमाणा न आगाः दुष्वाचे भद्रा सुमनस्यमाना त्वया युक्तानुदमाना दुरुक्तान् बृहत्वदेव विदथे सुवीराः त्वया युक्तर्षिर्भवति देवि त्वया ब्रह्मागतप्रेरितत्वया त्वया जुष्टश्चित्रं विन्दते वसुतानो जुषत्सद्रविणो न मेधे मेधाम् इन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना विभावाधत्तां पुष्करप्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः देवी मेधा सरस्वती सामा मेधा सुरभिर्विशतागस्वाः आमा मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगन्या ऊर्जस्वती पयसा पिम्बमाना सामा मेधा सुप्रतीकाजुषन्ताम्। ॐ हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। नमस्कारः। शुभंकर महोदयाय धन्यवादाः ज्ञाप्यन्ते। स्वातंत्र्य संगीतं विना स्वातंत्र्य दिवस परिपालनं न पूर्णताम् एति इत्यतः स्वातंत्र्य गीतं गायति विवेकानंद विश्वविद्यालयीया छात्रा पृथा साहा तामनुरुन्धे गीतेन सभायाः शोभां वर्धयतु इति। सर्वेभ्यो नमो नमः। इदानीम् आरभते। भारत आजियो भूलेने विराट महाभारते देश हराए से हराए आता हो भगवान भारत आजियो भोलेने विराट महाभारते ताहार खातो शक्ति दियाছে প্রেম ভক্তি আজো বেঁচে আছে তাহার খাতো শক্তি দিয়াছে প্রেম ভক্তি আজো
বিকাশে তারা সারে জানে আর রেখেছে সে ভগবত জ্ঞান ভারত আজিও ভোলেনি বিরাট মহাভারতের দেহের জীর্ণ পিঞ্জরে তার প্রাণ কালে নিরাশায় দেহের জীর্ণ পিঞ্জরে তার প্রাণ কালে নিরাশায় সম্ভবামি যুগে যুগে বাণী সম্ভবামি যুগে যুগে বাণী ভুলিতে পারি না সেই আশ্বাসে আজ নব অনুরাগে পাষাণ ভারতে বিরাট চেতনা জাগে সেই আশ্বাসে নব অনুরাগে পাষাণ ভারতে বিরাট চেতনা জাগে জেগেছে সুপ্ত সিংহ এসেছে দেব কৃপা সিংহ এসেছে দেব কৃপা ভারত আজিও ভোলেনি বিরাট মহাভারতের দেশ হারাইছে হারাই আর তাও ভগবান ভারত আজিও ভোলেনি বিরাট ভারত আজিও ভোলেনি বিরাট ভারত আজিও ভোলেনি বিরাট মহাভারতে नमस्कार कृथायै धन्यवादाः ज्ञाप्यन्ते। सम्प्रति संक्षेपेण स्वतन्त्रता माहात्म्यं निगदयितुं केन्द्रीय संस्कृत विश्वविद्यालयस्य शोधच्छात्रं संदीप चैटर्जीं प्रार्थये। नमस्कारेभ्यः शुभ संध्या। सर्वेभ्यः स्वातंत्र्य दिवसस्य हार्दाः शुभकामना। अधुना अहं संक्षेपेण स्वतंत्र दिवस सम्पर्के किञ्चित् वच्मि। सर्वेषां राष्ट्राणाम् ऐतिहासिक घटना सूचकानि कतिपयानि राष्ट्रीयपर्वाणि भवन्ति। तानि च इमानि सन्ति: स्वतंत्रता दिवसः, गणतंत्र दिवसः, गान्धी जयन्तिश्च। स्वतंत्रता मानवस्य स्वभावः अस्ति। अल्प वयसः बालकः अपि कस्यापि नियन्त्रणे वसितुं न वाञ्छति। भारतवर्षस्य इतिहासे स्वतंत्रता दिवसः नाम प्रमुखं राष्ट्रियं पर्वं भारतीय जनानां गर्वस्य गौरवस्य च आस्पदं विद्यते। परतन्त्रतायां स्वर्गम् अपि सुखं नगण्यं प्रतिभाति। स्वतन्त्रे अल्पमपि सुखं स्वर्गसुखमिव प्रतिभाति। एतदर्थं देशभक्तैः प्रारब्धस्य अहिंसा आन्दोलनस्य प्रयोगः अद्य चरितार्थः अभवत्। तस्मात् कालात् आरभ्य प्रतिवर्षम् इदं पर्व तस्मिन् एव दिनाङ्के सम्पूर्णे देशे समायोज्यते।
अवसरे अस्मिन् देश संरक्षणार्थं सर्वैः देशवासिभिः येन केनापि प्रकारेण संकल्पः गृह्यते। भारतवर्षे पर्वाणां विशिष्टं स्थानं वर्तते। यथा निखिल भारते सम्पूर्णे वर्षे बहुविधाः उत्सवाः भवन्ति, तथैव वयं स्वतन्त्रता दिवसः अपि अगम्य उत्साहवतां भारतभूमि निवासीनां नेतृवर्याणां च प्रयत्नशतैः प्रसूतः कोऽपि अभिनवः उत्सवः अस्ति। अयं भारतीय इतिहासे स्वर्णिमो दिवसः सर्वैरपि एकमतेन स्वीकृतः। अस्माकं देशोऽयं आङ्ग्लदेश वास्तव्य शासकैः पराधीनः आसीत्। महात्मा गान्धिनः अन्येषां च महापुरुषाणां महत्यागेन प्रयासेन च मुक्तः अभवत्। दिवसेऽस्मिन् 14 दिनाङ्कस्य समाप्तौ अर्धरात्रौ 15 दिनाङ्कस्य आरम्भे स्वतन्त्रताम् आप्नोत्। अयं दिवसः सर्वेषां भारतीयानां त्यागस्य तपसः पूर्णस्य च परिचायकः अस्ति। ऐः स्वकीय राष्ट्रस्य स्वतन्त्रतायै सर्वेषां लौकिकसुखानां परित्यागः विहितः। भिक्षुकेभ्यः, दीनेभ्यः, अनाथेभ्यः भोजनवस्त्रादि पर्वं स्वतन्त्र दिवसस्य पवित्रे पर्वणि विहितम्। दिल्ली नगर्याम् अस्य स्वतन्त्र दिवसस्य आकर्षणं विशेषतं भजते। तत्र एतत् पर्व लालकिला इत्यस्मिन् स्थाने सम्पद्यते। देशस्य प्रधानमन्त्री लालकिला इति नामस्थानस्य प्राचीरात् एव देशवासिनां कृते सन्देशं ददाति। अस्मिन् अवसरे सर्वे जनाः तान् देशभक्तान् श्रद्धया स्मरन्ति। एषां प्रयत्नैः अस्माभिः स्वतन्त्रता प्राप्ता। तत्र प्रधानमन्त्री ध्वजारोहणं च करोति। अस्मिन् पुनीते कार्ये झांसी इत्यातस्य रानी लक्ष्मीबाई इत्यादिभिः महती भूमिका प्रारब्धा। तदा प्रवृत्ति स्वतन्त्रतायाः संघर्षोऽयं भारतीयैः प्रारम्भः कृतः। संघर्षे अस्मिन् आबालवृद्धाः, युवकः, युवतयः सर्वे एव सम्मिलिताः अभवन्। कांग्रेस नाम्नी संस्थायाः अपि स्थापना कृता भारतीयैः नेतृभिः। इमां संस्थां महात्मा गान्धी महाभागेन नेतृत्वं प्रदत्तम्। प्राचीनसमये आङ्ग्लजनाः व्यापारवाजेन भारतवर्षे आगच्छन्। अनन्तरं च स्वकुटिलरीत्या तस्य देशस्य उपरि अधिकारं कृतवन्तः। परस्परविवादेषु निमग्नाः भारतीयाः तेषाम् आङ्ग्लजनानां दास्यशृङ्खलासु निबद्धाः सञ्जाताः। किञ्चित् कालान्तरम् एभिः भारतवासिभिः स्वत्रुटिं विचिन्त्य दासशृङ्खलां त्रुटयितुं प्रयत्नानि आरब्धानि कृतानि। आङ्ग्लैः स्वप्रभुत्व रक्षणार्थं स्वतन्त्र अस्य दमनस्य प्रबलतया कृतम् आसीत्। ते सर्वेभ्यः देशभक्तेभ्यश्च यातनां महतीं दत्तवन्तः। किन्तु यातनाः एताः षोडभ्यः अपि देशभक्त्याः भारतीयाः स्वतन्त्र संघर्षात् विमुखाः न भवन्। संघर्षेऽस्मिन् क्रान्तिकारिणः देशभक्ताः अपि महत् योगदानं कृतवन्तः। शनैः शनैः आङ्ग्ल शासकाः भारतीयानां स्वतन्त्र संघर्षे पराजिताः अभवन्। देशभक्तानां दीर्घकालिकं प्रयत्नं सफलं सञ्जातम्। भारतमाता मुक्ता जाता परतन्त्र शृङ्खलाभ्यः। स्वतन्त्रता प्राप्तिकाले तुमुल शङ्खध्वनैः विविधश्च अन्यैः वाद्यैः माङ्गलिक समारोह समापद्यत। भारतमाता वन्दे मातरं, जय महात्मा गान्धी इत्यादिभिः उच्चघोषैः गगनमण्डलं व्याप्तम् अभवत्। मन्दिरेषु भक्तजनैः भगवन्तं प्रति धन्यवाद स्वरूपिणी प्रार्थना कृता। विद्यालयेषु गुरुजनैः मधुराणि वितरितानि। तदनन्तरकाले सर्वेषां भारतीयानां
भारत देश अमर रहे इति ध्वनिना संपूर्णं नभमण्डलं व्याप्तं संजातम्। तस्मिन् दिवसे संपूर्णे अपि देशे प्रातः काले ध्वजारोहण, प्रभातभेरी, भाषणानि, मिष्टान्न वितरणम् इत्यादीनि कार्याणि क्रियन्ते। अवसरेऽस्मिन् मुख्यालयेषु जिलाधीश महोदयैः पर्व एतत् सोत्साहम् आयोज्यते। सः प्रथमः स्वतन्त्र दिवसः आसीत्। तस्य आयोजनाय चतुर्दशाधिकारात् एव देशकर्णधारैः स्थाने स्थाने कदलीवृक्षैः द्वाराणि निर्मितानि, राजमार्गस्य उभयतः तोरणानि रचितानि। तेषु सुसज्जितेषु द्वारेषु गान्धीद्वारं, जवाहरद्वारं, सुभाषद्वारं, आजादद्वारं, भारतमातुः द्वारं, देशभक्तद्वारं, स्वतन्त्रताद्वारम् इत्यादीनि पदानि लिखितानि आसन्। स्थाने स्थाने भारतीय ध्वजस्य अपूर्वा एव शोभा आसीत्। अगस्त मासस्य 15 दिवसे प्रातः कालात् एव जनसमूहः प्रभातभवनानन्तरं 10:30 वेलायां राष्ट्रियध्वजोत्तोलनम् अकारि तदनीन्तनैः अधिकारिभिः। तद्दिनं सर्वेषां गृहाणि राष्ट्रियध्वज विभूषितानि समभवन्। सर्वे राष्ट्रध्वजवन्तः भीताः संकल्पश्च कृतः यत् राष्ट्रध्वजस्य अस्य कदापि तिरस्कारम् अवहेलां च वयं न कुर्मः इति। आकाशवाणीतः सर्वत्र समाचारपत्रं कारितम्। अयम् उत्सवः सर्वेभ्यः उत्सवेभ्यः अपूर्व समारोहजनकः समभवत्। अस्मिन् एव अवसरे बालाः, बालिकाः, युवानः, युवतः, वृद्धश्च द्विगुणेन उत्साहेन परिपूरिताः तथा समवेताः सञ्जाताः। यथा गोप्यः रासलीलायां। तदनन्तरं मिष्टान्न वितरणस्य आयोजनमपि अभवत्। एतेन अनुमीयते अस्माकं देशो अयं न चिरकालादेव सुखसमृद्धो भूत्वा सर्वदेशाग्रणी न समभविष्यति इति। वन्दे मातरम् इत्युक्त्वा अत्रैव अहं विरमामि। संदीप महोदयाय धन्यवादाः ज्ञाप्यन्ते। अत्र अस्माभिः सह विवेकानंद विश्वविद्यालयस्य एकः महाराजः अस्ति, विनोद महाराजः, स्वामी वेदतत्त्वानंद महाराजः। अहं महाराजान् अनुरुन्धे किञ्चित् वक्तुम्। अहं किञ्चित् वक्तुम् इच्छामि। नमस्कारः सर्वेभ्यः नमस्कारः। वस्तुतः महाराजः वर्तते स्वामी वेदतत्त्वानंद महाराजः। इमे महाराजाः रामकृष्ण मिशन विवेकानंद विश्वविद्यालयः इति सर्वैः श्रुतः प्रायः। अस्मिन् विश्वविद्यालये स्वामी वेदतत्त्वानंद महाराजाः निश्चल महाराजा नाम्ना प्रख्यातः। इमे महाराजाः संस्कृत विभागस्य स्थापनं तत्र कृतवन्तः। पुनः संस्कृतस्य अधुना यः नाम या प्रक्रिया प्रचलति, वस्तुतः एतेषामेव आशीर्वादेन, आशीर्वचनेन वा एतेषां प्रयासेन वा तत् सम्प्रति अधुनापि प्रचलति। अहं संवित् संस्कृत पक्षतः स्वामी वेदतत्त्वानंद महाराजान् प्रार्थये। पुनश्च संवित् संस्कृत पक्षतः पुनः मम पक्षतः हार्दिकं सुस्वागतम् अहं व्याहरामि महाराजेभ्यः। पुनः इमे महोदयाः महाराजाः आगताः इति एतेषाम् अस्माकं अस्याः सभायाः महत् गौरवं भवति। तस्मात् महाराजा अनुरुन्धे अहं किञ्चित् स्वाधीनता दिवसम् उपलक्ष्य किञ्चित् अस्मान् प्रचोदयन्तु इति। नमस्कारः। सर्वेभ्यः छात्रेभ्यः नमस्कारः। मम ध्वनिः श्रूयते वा? आं महाराज, श्रूयते। वस्तुतः मम केवलम् उपस्थितिः प्रार्थिता आसीत्,
किमपि वक्तव्यमिति सूचना पूर्वं न दत्ता, अतः किमत्र वक्तव्यमिति अहमपि बोद्धुं न शक्नोमि। तथापि प्रसिद्धोऽयं विषयः यदस्माकं स्वतन्त्रतादिवसः इति। तद्दिवसम् उपलक्ष्य किञ्चित् वक्तव्यमिति अनुरोधः कृतः। वस्तुतः अस्मद्देशस्य एते सर्वेपि महाविद्यालयीयाः छात्राः अथवा स्नातकोत्तरपरीक्षाम् उत्तीर्णाः अपि एतेभ्यः एतद्दिवसस्य माहात्म्यं किमपि वक्तव्यम् इति आवश्यकं नास्ति इति मन्ये। तथापि इतिहासस्य विस्मरणं, विकृतीकरणम् इत्यादिकं भवति क्वचित्। अतः अस्माकं विद्यालयेषु ये पाठ्यक्रमाः भवन्ति तत्र अस्माकम् इतिहासस्य यथावत् प्रकटनं कदाचित् न क्रियते, कदाचित् न सम्भवति, परन्तु वयम् इदं बोद्धुं शक्नुमः यत् अस्माकम् इयं या स्वाधीनता सा राजनैतिकी स्वाधीनता वर्तते। राजनैतिकी इत्यस्य अर्थः अयं भूभागः एतैः अधिकारिभिः एतद्देशनिवासिभिः व्यवस्थापयिष्यते, एतेषां काचित् संविधानं भविष्यति अथवा नियमावली भविष्यति, तदनुसारेण एते स्वकीयं जीवनं प्रचालयिष्यन्ति। सामाजिकं वैयक्तिकं तु स्वातन्त्र्यं स्यात्। एतदर्थम् अयं महान् प्रयासः बहुभिः जनैः कृतः। नैके दिवङ्गताः, मृताः, मारिताः, तेषां त्यागेन प्रयासेन च वयं स्वतन्त्राः। अतः एव तेषां तत् स त्यागः, स प्रयासः अस्माभिः एतद्दिवसे स्मरणीयः। अपि च तत्स्मरणोत्तरं तैः इदं स्वातन्त्र्यं किमर्थं सम्पादितम् इत्यस्य चिन्तनं कृत्वा अग्रे अस्माकं देशस्य इतोपि उन्नतिः कथं स्यात् इति भावना अपि मनसि आवश्यकी। केवलं स्वतन्त्रः अयं देशः, स्वयं शासनम् अस्य अस्माभिः कर्तुं शक्यम् इति अयं भागः आङ्ग्लैः न चिन्तितः। ते उक्तवन्तः यत् भारतीयाः यदि स्वातन्त्र्यं लभेरन् तर्हि स्वदेशं चालयितुं ते असमर्थाः सन्ति, अतः तेभ्यः स्वातन्त्र्यं न देयम्। परन्तु यथा प्रधानमन्त्रिभिः अद्यैव उक्तं यत् ते तथा वृथा चिन्तितवन्तः, तथापि अस्मद्देशे यदि वयं पश्यामः, अस्माकं शिक्षणव्यवस्था, अर्थव्यवस्था इत्यादिषु विषयेषु यदा अस्माकं देशस्य या अर्थव्यवस्था आसीत् स्वाधीनतायाः काले, तदा आरभ्य अद्य यावत् अधोगतिः वर्तते, उन्नतिः तथा नास्ति। तस्य एकां तुलनां वयं कर्तुं शक्नुमः। अस्माकं यद् रूप्यकं वर्तते, रुपी नाणकम् अथवा अस्माकं मुद्रा, तस्याः डॉलर तुल्यं मूल्यं यदस्ति, अपि च तदानीं ये देशाः स्वातन्त्र्यं लब्धवन्तः तेषां रूप्यकस्य अथवा तेषां तत् या मुद्रा वर्तते तस्याः डॉलर तुल्यं मूल्यम् इति चिन्त्यते, तर्हि अस्माकं महती अधोगतिः दृश्यते इति स्पष्टम्। अपि च वयमिदमपि जानीमः यत् अस्मद्देशे यदा अद्यैव प्रधानमन्त्रिभिः यथा उक्तं, यदि अस्माभिः विषाणु प्रतिरोधकम् औषधम्, एंटीवायरस अथवा वैक्सीन तन्निर्माणस्य सामर्थ्यं यदि अस्माकं न स्यात् तर्हि ईदृशी स्थितिः उत्पन्ना स्यात् इति चिन्त्यताम्। 30 कोटिः लोकसंख्या, जनसंख्या अस्माकं वर्तते। तेभ्यः सर्वेभ्यः इदम् औषधं कथं दातुं शक्यम्
इतः पूर्वम् अस्माभिः इदं सामर्थ्यं सम्पादितं नासीत्, तद् अधुना कथञ्चित् तस्मिन् क्षेत्रे अस्ति इति स्वातन्त्र्यम्। वैद्यकीय क्षेत्रे स्वातन्त्र्यं, स्वाधीनता, अन्यथा पराधीनता एव आसीत्। यदि तदौषधम् अस्माभिः न निर्मितं स्यात् तर्हि वयं पराधीनाः एव। तस्मात् मया आदौ यदुक्तम्, इदम् अस्माकं राजनैतिकं स्वातन्त्र्यं वर्तते। बहुषु क्षेत्रेषु अस्माकं स्वातन्त्र्यम् अधुनापि नास्ति। वैद्यकीय क्षेत्रे नास्ति, सॉफ्टवेयर क्षेत्रे नास्ति, अर्थक्षेत्रे नास्ति। अर्थक्षेत्रे कथं नास्ति इति चेत् वयं यदि अस्माकं ये यानि शिल्पानि सन्ति, उद्योगाः सन्ति, कंपनी, तेषु विदेशीयमुद्रायाः निवेशः प्रायः 70-75% विद्यते। यदि अस्मद्देशस्य एतानि शिल्पानि एवं रूपेण वैदेशिकैः धननिवेशेन चाल्यन्ते तर्हि अवश्यं वयं पराधीनाः। यतोहि यद्यपि अस्माभिः उच्यते इदं शिल्पम् अस्मद्देशीयम्, अर्थात् अस्मद्देशनिवासी कश्चित् आरब्धवान्, अस्मद्देशे वर्तते, अत्रैव तस्य किं तत् वक्तुं शक्नुमः, वृत्त्यादिकं वर्तते, परन्तु वास्तविकं स्वामित्वं तु परकीयानाम् अस्ति इति अवधेयम्। यदि भवन्तः न जानीयुः अवश्यं तत्र गूगल इत्यादिकं साहाय्यं स्वीकर्तुं शक्यते। अतः अर्थविषये अपि अस्माकं स्वाधीनता एतावता नास्ति। अस्माकं देशस्य रक्षार्थं या सामग्री आवश्यकी तस्यापि क्रयणम् अस्माभिः विदेशतः बाहुल्येन क्रियते। इदानीम् अद्यैव प्रधानमन्त्रिभिः उक्तम् INS विक्रान्त इति नामोल्लेखः कृतः। अस्मद्देशे निर्मिता इयं नौका, सेनानौका, अद्य अस्माभिः कथञ्चित् स्वातन्त्र्यं तस्मिन् क्षेत्रे ईषल् लब्धम्, परन्तु अधुनापि विदेशतः एव अस्माभिः सामग्री क्रयणं क्रियते। यदि तादृशी सामग्री अस्मद्हस्ते न स्यात् तर्हि वयं स्वस्य देशस्य रक्षणं कर्तुम् असमर्थाः इति स्पष्टं भाति। अतः वयम् अस्मद्देशस्य रक्षणार्थं यादृशीं व्यवस्थां कर्तुम् इच्छामः तादृशी व्यवस्था अस्माभिः स्वतः कर्तुं न शक्यते। यन्त्रसामग्रीक्रयणं विदेशतः कर्तव्यं भवति। यदि कथञ्चित् तैः देशैः तत् सा सामग्री अथवा तत् तन्त्रज्ञानम् अस्मभ्यं न दीयते तर्हि अस्माकं कीदृशी दुर्दशा स्यात् युद्धकाले इति चिन्तयितुं शक्यते। अतः बहुषु क्षेत्रेषु अस्माकम् अधुनापि पराधीनता वर्तते। तस्य मुख्यं कारणम् अस्माभिः अस्मद्देशस्य केवलं यदा वयं विद्यालयं गच्छामः तदा भारतं मम देशः, सर्वे भारतीयाः मम बान्धवाः इत्यादिकं कदाचित् पठितं स्यात्। भारत मेरा देश है, सभी भारतीय मेरे बान्धव है, एवं रूपेण किञ्चित् उक्तं स्यात्। परन्तु यदा वयं मार्गेण गच्छामः, स्वस्य गृहात् बहिः मार्गे नगरे यत्र कुत्रापि भवामः, तदानीं तत्रत्या भूमिः, तत्रत्या या सम्पत्तिः सा मदीया वर्तते। यथा मम गृहस्य वस्तु मदीयम् अस्ति, तद्वत् मार्गे स्थिता सर्वकारीया सम्पत्तिरपि मदीया वर्तते। यतोहि अयं देशः मम, तर्हि देशस्य भूमिरपि मम, एवञ्च इयं सम्पत्तिरपि ममैव। परन्तु यदा कदापि विद्रोहः क्रियते, कुत्रचित् वङ्गभाषायाम् उच्यते धर्मघट्, यथा मार्गावरोधादिकं क्रियते, तदानीं जनाः सर्वकारीयसम्पत्तेः नाशं कुर्वन्ति, ज्वालयन्ति। किं ते नावगच्छन्ति यत् स्वस्य गृहे एव दाहः क्रियते इति। एतेन इदं स्पष्टं भवति यद् वयं केवलं मुखेनैव वदामः भारत मेरा देश है, परन्तु
तथा वास्तविकी भावना अधुनापि न दृश्यते। यदि तादृशी भावना स्यात् तर्हि सर्वेषु क्षेत्रेषु अस्माभिः संपूर्णं स्वातन्त्र्यं कर्तुं शक्यम् आसीत्। महाराज परन्तु बहुषु क्षेत्रेषु निमेषेण समापयामि। बहुषु क्षेत्रेषु अस्माकम् अधुनापि भ्रष्टाः अधिकारिणः विद्यन्ते। ते यतोहि भ्रष्टाः अतः अस्माकं तेषु क्षेत्रेषु तादृशी उन्नतिर्नास्ति, न सम्भवति इति न, सर्वं सुसम्भवम् अस्माकं तथा बौद्धिकम् आर्थिकं च सामर्थ्यं वर्तते। चन्द्रयानं प्रेषयितुं समर्थाः वयम्। अतः अस्माभिः अयं देशः मदीयः वर्तते, यथा मदीयं गृहं मदीयम् अस्ति तादृशी भावना यदि पोष्यते तर्हि अवश्यं वयं पूर्णरूपेण सर्वेषु क्षेत्रेषु स्वतन्त्राः भवितुं शक्नुमः इति उक्त्वा अहम् अत्र विरमामि। मदीयेभ्यः छात्रेभ्यः मम आह्वानार्थम् अहं धन्यवादान् ज्ञापये। स्वामी वीरदत्तानंद महाराजेभ्यः संवित् पक्षतः पुनः मम पक्षतः हार्दिकं धन्यवादम् अहं ज्ञापयामि। अधुना अस्माकं विशिष्टाः अतिथयः कुलपतयः के.बी. सुब्बरयुडु महोदयाः अत्र समुपस्थिताः। तेभ्यः अहं संस्कृतपक्षतः पुनः अस्मत् पक्षतः अहं स्वागतं व्याहरामि। सम्प्रति नेपालदास महोदयम् अहं प्रार्थये यत् महोदयस्य परिचयं कारयन्तु इति। नेपालदास महोदयः। सर्वेभ्यः नमस्कारः। अद्य अस्मिन् दिने अस्मासु उपस्थिताः केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिचरणाः प्रोफेसर् के.बी. सुब्बरायुडु महाभागाः। के.बी. सुब्बरायुडु महाभागाः मूलतः आन्ध्रप्रदेशीयाः, हैदराबादस्थः। अधुना केन्द्रीयसंस्कृतविश्वविद्यालये कुलपतिपदे नियुक्ताः वर्तन्ते। अस्य शास्त्री सम्पूर्णानन्द संस्कृत यूनिवर्सिटीतः अस्ति। पुनश्च आचार्यः PhD बनारस हिंदू यूनिवर्सिटीतः कृतवन्तः ते। अनन्तरं राष्ट्रीय संस्कृत संस्थानं यत् अधुना केन्द्रीय संस्कृत विश्वविद्यालयरूपेण अस्ति, तत्र रजिस्ट्रार् रूपेण 2011 to 2013 यावत् कार्यं कृतवन्तः। पुनश्च प्रिन्सिपल रूपेण श्री सदाशिव कैंपस, वेदव्यास कैंपस, एकलव्य कैंपस, रणवीर कैंपस, रघुनाथ कैंपस एतेषु स्थलेषु कार्यं कृतवन्तः। अपि तु अमेरिका प्रदेशे अपि US मध्ये अपि तत्र कार्यं कृतवन्तः। एतेषां गोल्ड मेडल त्रयं वर्तते। सब कहाँ से मिला इसको? महोदय। हाँ, उच्चतम। अहम् अधुना महाभागान् अनुरुन्ध्य यद् स्वभाषया स्ववाग्वचभिः अस्मान् किञ्चित् स्वाधीनतादिवससम्बन्धे पुनश्च वेदान्तविषये तस्य वेदान्त नाम किं वा एतद् यावत् शक्यते यत्किमपि यावत् इच्छन्ति यथासमयं तद् कृपया कथयन्तु। धन्यवादाः। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्याभ्यासं करोम्यत्र सिद्धि सहनावतु सहनौ भुनक्तु सावीर्यं करवावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम तत्सत्। ओम
अद्य अस्मिन् कार्यक्रमे समुपस्थितानां सर्वाणां सर्वेषामपि धन्यवादान् वितीर्य भारतदेशस्य स्वातन्त्र्यदिनोत्सवम् अस्माभिः अद्य सञ्चाल्यते क्रियते। अतः स्वातन्त्र्यदिनम् उपलक्ष्य सर्वेभ्यः शुभकामनाः। संस्कृतभाषा अस्माकं प्राचीनानां व्यावहारिकभाषारूपेण आसीत्। सर्वेषामपि प्रान्तीयानां स्वकीयप्रान्तीयभाषा मातृभाषा इति रूपेण व्यवह्रियते। किन्तु संस्कृतभाषा कस्य मातृभाषा वा कीदृशी भाषा वा इति वक्तुं केनापि न शक्यते। कस्य भाषा तो मातृभाषा कथनेन तो मात्रा भाष्यते इति मातृभाषा। तो पित्रा न भाष्यते वा तो पितृभाषा कथं नास्ति। तो पिता गृहे भाषति न वा सो भाषते एव। तो वदति किंचित शृणोति किंचित। अतः पितृभाषा का अस्ति कथं नास्ति इति विचारणीयमस्ति। किन्तु अस्माकं संस्कृतभाषा पितृभाषा अस्ति। यतो अस्माकं पितृपितामहाः सर्वेपि ऋषयः सन्ति। अतः अस्माकं किं गोत्रम् इति पृच्छति चेत् सर्वे वदन्ति भारद्वाजगोत्रः, विश्वामित्रगोत्रः, शाण्डिल्यगोत्रः इति। सर्वेषां ऋषीणामेव गोत्रं तेषां नाम्ना व्यवह्रियते अस्माभिः, न तु गार्गीगोत्रः सुलभागोत्रः इति। अतः तेषां ऋषीणां भाषा ते अस्माकं पूर्वजाः तेषां भाषा अस्माकं परंपरया आगता अस्ति। सा भाषा पितृभाषा। अतः संस्कृत भाषा अस्माकं कृते पितृभाषा भवति। अतः मातृभाषायाम् अधिकारः अस्ति किन्तु मातृसम्पत्तौ अधिकारः नास्त्येव। बालकः बाल्यकालादारभ्य मातुः सन्निधौ तिष्ठति। अतः मातृभाषामेव शृणोति अधिकतया। मातृभाषां प्रथमम् अभ्यस्यते। किन्तु पितृभाषा स्कूल के बाद गच्छति तथैव भविष्यति। अतः अद्य वेदान्तस्य विषये संगोष्ठीद्वारा सर्वेषामपि ज्ञानं भवेत् इति अस्माकं डॉक्टर नेपाल महोदय प्रारम्भं कृतवान्। वेदांतो नाम किं? सर्वे वेदान्ति वेदांतो नाम उपनिषत् प्रमाणम् इति वेदान्तसारे अस्ति एव। वेदानाम् अन्तिमो भागः वेदान्तः। वेदेषु भागचतुष्टयमस्ति। संहिताभागः, ब्राह्मणभागः, आरण्यकभागः, उपनिषद्भागः इति। अस्माकं कृते वेदाः प्रमाणग्रन्थाः सन्ति। अतः मानवानां जीवनशैली कथं भवेत् इति भगवता एव अपौरुषेय वेदद्वारा सूचितवान्। भगवान् एव सूचितवान्। वेदे 4 भागाः सन्ति। अस्माकं मानवजीवनेपि सन्ति। ब्रह्मचर्याश्रम, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्यासाश्रमः इति। अतः बाल्यकाले
यावत्पर्यन्तं पञ्चविंशतिवर्षीय भवति सा बालकः तावत्पर्यन्तम् अध्ययनं करोति। वेदाध्ययनादिकं कृत्वा योग्यतां सम्पादयति। अतः संहिताभागः अवश्यं बाल्यकाले अभ्यस्यते। अस्माकं परम्परा एवमस्ति। शैशवेभ्यस्तु विद्यानां यौवने विशेषिणां वार्धक्यमृत्युवृत्तीनां योगेनान्ते तनुत्यजाम् इति। अतः बाल्ये काले विद्याभ्यासनं कर्तव्यमिति वेदस्य प्रथमभागः ब्रह्मचर्य अवस्थायां भवति। तदनन्तरं समावर्तनं कृत्वा गुरुकुलात् आगत्य द्वितीयभागः अस्ति ब्राह्मणभागः, अनुष्ठानभागः। गृहस्थो भूत्वैव यज्ञयागादिकर्म कर्तुं समर्थो भवति, अधिकारी भवति, अन्यथा न। अतः गृहस्थाश्रमं प्रविश्य द्वितीयभागः ब्राह्मणभागः अभ्यस्यति। तदस्माकं कृते आवश्यकमस्ति। अपत्यस्य यथापत्यं तदात्मानं नूनं सृजेत्। यथा पुत्रस्य विवाहानन्तरं पुनः पौत्रः गृहे आगच्छति, तदा पिता पुत्रस्य स्कन्धोपरि सर्वः भारः स्थापयित्वा सर्वं भारम् अरण्यं गन्तव्यमस्ति। अतः वानप्रस्थाश्रमे गृहे न तिष्ठतु, आश्रमेषु गच्छतु। वने आश्रमाः तिष्ठन्ति, ऋषीणां पार्श्वे गत्वा वैराग्यस्य अभ्यासं कर्तव्यं। तत्र क्षणे हि अभ्यासं कृत्वा वैराग्यं सम्पाद्य चतुर्थाश्रमस्य अधिकारी भविष्यति, चतुर्थाश्रमाय अधिकारी भविष्यति। तदेव संन्यासाश्रमम् इत्युच्यते। चतुर्थाश्रमं वेदस्य चतुर्थभागः उपनिषद्भागः अस्ति। तत्र वेद नाम अन्तिमभागत्वात् वेदान्त इत्युच्यते। वेदान्तस्य तात्पर्यं यत्र भवति तद् ज्ञातव्यमस्ति। वेदानां तात्पर्यं किमस्ति? वेदानां तात्पर्यज्ञानाय षड्विधलिङ्गानां ज्ञानम् आवश्यकमस्ति। उपक्रमः, उपसंहारः, अभ्यासः इत्यादि। अतः तदनुसारं यदि विचार्यमाणे सति वेदानां तात्पर्यम् अद्वितीयब्रह्मणि अस्ति। तत्तु वेदानाम् अन्तिमभागः इति कथनेन वेदान्तशब्देन अद्वितीयब्रह्मणि तात्पर्यं न आगच्छति। अतः वेदानाम् अन्तिमभागः इत्यत्र वेद जानाति इति क्रियायाः समाप्तिः, अन्तः समाप्तिः यत्र भवति स वेदान्तः। वेद जानाति इति क्रियायाः अन्तः समाप्तिः यत्र भवति स वेदान्तः। अतः निष्क्रियत्वं ब्रह्मणः स्वरूपमस्ति। यत्र प्राप्य सर्वाः क्रियाः निष्क्रियाः भवन्ति। अतः तद् ब्रह्म केवलम् अस्माकं वेदान्तशब्दवाच्यं भवति। यस्मिन् ज्ञानेन अस्माकं मुक्तिप्राप्तिः यत् साक्षात् अपरोक्षात् ब्रह्म, साक्षात् अपरोक्ष ब्रह्मज्ञानेनैव मानवानां मुक्तिर्भवति इति वेदानां तात्पर्यं तत्र अस्ति। अतः तादृशवेदान्तशास्त्रस्य संस्कृतमाध्यमेन अध्ययनम् अध्यापनं सदा कुर्वन्तु। तेनैव अस्माकं मानवजीवनस्य लक्ष्यं भवति। अतः मनुष्यस्य लक्ष्यमस्ति चतुर्णां प्रश्नानां सम्यक् समाधानं प्राप्तव्यमिति। ते प्रश्नाः सन्ति। प्रथमः को वै कर्ता विद्यते। द्वितीय प्रश्न कया सामग्र्या जगतः निर्माणं कृतवान्। तृतीय प्रश्नः। चतुर्थः अस्ति निमित्तकारणं किं, निर्माता कः इति
ज्ञानार्थमेव मानवदेहस्य सम्पादनम् अस्माभिः कृतं तदा एव मानवजन्मनः सार्थक्यं भवति इति अवश्यं सर्वेषां दर्शनानां तात्पर्यं तत्रैव अस्ति। सर्वे एते चत्वारः प्रश्नाः सर्वेषु दर्शनेषु दृश्यन्ते अतः सर्वेषां दर्शनानां तात्पर्यं तत्रैव अस्ति। केनापि दर्शनेन केनापि मार्गेण गन्तुं शक्यते। अतः सुरेश्वराचार्यः स्वकीय वार्तिकायाम् उक्तं यया यया भवेत् पुंसाम् उत्पत्ति प्रत्यगात्मनि सा सैव प्रक्रिया सेव्या सा च साध्वी अनवस्थिता। यया यया प्रक्रिया तत् आत्मज्ञानं भवेत् सा प्रक्रिया एव अस्माकं साधुः अस्ति। केचन भक्तिमार्गेण केचन योगमार्गेण केचन ज्ञानमार्गेण केचन कर्मणा केन भवतु किन्तु लक्ष्यम् एकमस्ति तदेव अस्माकं जीवनस्य लक्ष्यं तत् प्राप्तव्यम् इति मनसि निधायैव संस्कृतभाषा एवं भाषायाः लक्ष्यं मनसि निधाय जीवनयापनं कर्तव्यं मुख्यतया। अतः अद्य स्वतन्त्रदिवसः स्वम् आत्मा इति आत्मनः स्वराज्यं प्राप्तव्यं स्वस्य अधीनम् अर्थात् आत्माधीनं भवितव्यम् अस्माकं जीवनं न तु इन्द्रियाधीनं न तु मनसा अधीनं न तु बुद्धेरधीनं भवितव्यम्। अतः स्वम् आत्माधीनं भूत्वा स्वराज्यं प्राप्तव्यं। स्वराज्यम् एवं स्वराज्यम् उभयोः सम्पादनं कर्तव्यम्। अस्मिन् समये सम्पूर्ण भारते सोल्लासेन स्वातन्त्र्य दिवमहोत्सवम् अधुना क्रियते अस्माभिः। सर्वेभ्यः धन्यवादाः। अस्माकं कर्तव्यमस्ति सम्पूर्ण भारते सर्वत्र ज्ञानमार्गः एव श्रेष्ठमार्गः इति तत् प्राप्त्यर्थमेव भक्तिमार्गः तत् भक्त्या प्राप्त्यर्थमेव कर्ममार्गः। कर्मणा जायते भक्तिः भक्त्या ज्ञानं प्रजायते ज्ञानात् मोक्षः इति शास्त्रेषु निर्णयः इति शङ्कराचार्यैः उक्तमस्ति। तो सर्वमपि अस्माकम् आवश्यकमस्ति। अतः अस्माकं हृदये ये दोषाः सन्ति मनदोषः विक्षेपदोषः आवरणदोषः दोषत्रयाणां निवारणार्थमेव निष्कामकर्म न चित्तशुद्धिः तपोयज्ञदानादिभिः शुद्धबुद्धिरिति आचार्यैः उक्तमस्ति। तपोयज्ञदानात् पावनानि मनीषिणां गीतायाम् उक्तमस्ति। कर्म अवश्यं कर्तव्यम् अस्माभिः चित्तशुद्ध्यर्थं निष्कामतया। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन फलाकाङ्क्षारहिते मार्गेणैव कर्म कर्तव्यमिति। चित्त एकाग्रता प्राप्त्यर्थमेव उपासना योगः प्राणायामादयः योगचित्तवृत्तिनिरोधः इति तद्वारा मनसः ऐकाग्रता सम्पादयितुं शक्यते। तृतीयमस्ति ज्ञानमार्गः येन अज्ञानेन आवृतं ज्ञानं तेन मुह्यन्ति जन्तवः इति गीतायाम् उक्तमस्ति। अज्ञानेन आवृतमस्ति ज्ञानं तद् ज्ञानेनैव तस्य आवरणस्य भङ्गः भवितुमर्हति इति ज्ञानमार्गोऽपि अस्माकं पालनीयः अस्ति। अतः इयं सर्वेपि एवं शास्त्राणां रहस्यं ज्ञात्वा अवश्यं जीवनलक्ष्यं साधयन्तु इति उक्त्वा विरमामि। धन्यवादाः। एतावत् कालं केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतयः के.वी. सुब्बरायुडु महाभागाः अस्माभिः सह आसन्। तेषाम् आशीर्वचनेन वयं कृतार्थाः मन्यामहे। महोदयेभ्यः धन्यवादान् ज्ञापयामः। महोदयेन वेदान्तस्य यत् मूलं तत्त्वं जीवनस्य लक्ष्यं मोक्षः स एव ब्रह्म इति विषये सम्यक्तया स्वभाषणं प्रदत्तवन्तः। पुनः जीवनस्य चत्वारः प्रश्नाः कथं मानवजन्मनः सार्थक्यप्रदानाय स्युः इत्यपि महोदयेन आलोचितम्। पुनः ज्ञानमार्गः कर्ममार्गः भक्तिमार्गश्च अनुसर्तव्यः इत्येवं रूपेण महोदयः अन्तिमे दोषत्रय निवारणं व्याख्याय स्व आशीर्वचोभिः अस्मान् कृतार्थान् विधत्तवन्तः इत्यतः महोदयान् वयं
धन्यवादान् ज्ञापयामः। सम्प्रति संक्षेपेण सर्वान् प्रति प्रदानाय अहं संवित् संस्कृत प्रतिष्ठानस्य मुख्य परिचालकाय सुमंत भास्कराय अनुरुन्धे। सर्वेभ्यः नमस्कारः। वस्तुतः महतः सन्तोषस्य हर्षस्य च अयं विषयः यत् अद्य भवतः ऑडियो ऑन करोतु, म्यूट कृतमस्ति। श्रूयते? सुमंत महोदय, आमाम् इदानीं वस्तुतः श्रूयते। महतः हर्षस्य अयं विषयः यत् संवित् संस्कृत इति प्रतिष्ठानं निःशुल्केन एव शास्त्रम् अत्र पाठयति। एवं रूपेण अद्य तस्मात् संवित् संस्कृतं प्रतिष्ठानाय अहं सर्वादौ धन्यवादं ज्ञापयामि। पुनश्च अद्य विशिष्टाः अतिथयः अत्र समागताः प्रोफेसर् सुब्बरायुडु महोदयाः। वस्तुतः इमे महोदयाः साम्प्रतम् एव केन्द्रीयसंस्कृतविश्वविद्यालये कुलपति पदम् अलङ्कृतवन्तः। तस्मात् बहु व्यस्तः सन्तः सत्सु अपि इमां सभाम् अलङ्कृतवन्तः। तस्मात् अहं महोदयान् गुरुचरणान् अहं प्रार्थये। पुनश्च अहं संवित् पक्षतः धन्यवादं ज्ञापयामि। पुनश्च महोदयान् प्रति अनुरोधः भवति यत् इतः परम् अस्य नाम संवित् संस्कृतम् इति प्रतिष्ठानस्य पक्षतः पुनः शास्त्रचर्चा भवति। पुनः महोदयान् प्रति वयम् अनुरोधं कुर्मः यत् भवन्तः पुनः आगच्छन्तु, पुनश्च अस्मान् प्रचोदयन्तु इति। महोदयेभ्यः धन्यवादाः। पुनश्च अत्र आगताः स्वामी वेदतत्त्वानन्द महाराजाः। इमे महाराजाः पूर्वम् एव उक्तं, पुनश्च उच्यते, रामकृष्ण मिशन विवेकानंद विश्वविद्यालये आसन्, सम्प्रति चेन्नई मध्ये सन्ति। इमे महाराजाः संस्कृतस्य नाम बेलूड मठे रामकृष्ण मिशन विवेकानंद विश्वविद्यालयः इति यत् प्रतिष्ठानं वर्तते तत्र संस्कृतस्य प्रतिष्ठानं नाम संस्कृतं प्रतिष्ठापितं तत्र। एवं तत्र संस्कृतस्य प्रक्रिया, तत्र संस्कृतेन सम्भाषणं, पुनश्च संस्कृतेन कथं शास्त्रस्य अध्ययनं, संस्कृतमाध्यमेन एव पठनं, संस्कृतमाध्यमेन लेखनं सर्वमपि तैः एव नाम तत्र प्रसारितं। तस्मात् अहं स्वामी वेदतत्त्वानन्द महाराजान् अपि अहं सुमंत भास्करः संवित् संस्कृतपक्षतः अहं हार्दिकं धन्यवादं ज्ञापयामि। पुनश्च मंगलं कृतवद्भ्यः शुभंकर सामंत महोदयेभ्यः अपि अहं धन्यवादं ज्ञापयामि। ततश्च पृथा सह महोदया स्वगीतेन अस्याः सभायाः शोभां वर्धितवती। तस्मात् पृथा सह महोदयै अपि अहं धन्यवादं ज्ञापयामि। सम्प्रति भविष्यति काले नाम इतः परं समापन सत्रस्य नाम अस्य सत्रस्य समापनार्थम् एकं संगीतं भवति। तस्मात् तं संगीतं करोति मोनालिसा राणा महोदया। तस्मात् अहं ताम् अनुरुन्ध्य संगीतं करोतु इति। वस्तुतः सा संस्कृतभाषां न जानाति, तस्मात् अहं वङ्गभाषायां कथयामि। मोनालिसा राणा महाशया तिनि এই যে সত্র চলছেন সেই সত্রের তিনি সমাপন সঙ্গীত তিনি প্রস্তাবন করবেন। তার জন্য আমি মোনালিসা রাণা মহোদয়কে আমি প্রার্থনা করি যে আপনি আপনার সঙ্গীতটি শুরু করতে পারেন। নমস্কার। ভারত আমার ভারতবর্ষ, স্বদেশ আমার স্বপ্ন গো, তোমাতে আমরা লোভিয়া জনম ধন্য হয়েছি ধন্য গো। ভারত আমার ভারতবর্ষ, স্বদেশ আমার স্বপ্ন গো, তোমাতে আমরা লোভিয়া জনম ধন্য হয়েছি ধন্য গো। কিরীটধারিণী তুষার সিংহে সবুজে সাজানো তোমার দেশ, কিরীটধারিণী
সাজানো তোমার দেশ, তোমার উপমা তুমি, তোমার উপমা তুমি, তোমার রূপের নাহি তো শেষ। সগুণ গহন তমসা সহসা আসে যদি নেমে আকাশে ভোর, হাতে হাত রেখে মিলে একসাথে আমরা আনিব নতুন ভোর। ভারত আমার ভারতবর্ষ, স্বদেশ আমার স্বপ্ন গো, তোমাতে আমরা লোভিয়া জনম, ধন্য হয়েছি ধন্য গো। শক্তি দায়িনী দাও মা শক্তি, ঘুচাও দীনতা ভীরু আবেশ। শক্তি দায়িনী দাও মা শক্তি, ঘুচাও দীনতা ভীরু আবেশ। আধার রজনী ভয় কি জননী, আধার রজনী ভয় কি জননী, আমরা বাঁচাবো এ মহাদেশ। রবীন্দ্রনাথ, বিবেকানন্দ, বীর সুভাষের মহা ধন্য হয়েছে ধন্য গো। বন্দে মাতরম। মোনালিসাকে অসংখ্য ধন্যবাদ জানাই। আমাদের আজকের অনুষ্ঠানের সমাপ্তি সঙ্গীতের মাধ্যমে সুন্দরভাবে আমাদের অনুষ্ঠানটিকে সমাপ্ত করার জন্য। এখন ইদাनीम् अहं शुभंकर महोदयं प्रार्थये शान्तिमन्त्रैः अस्माकं अद्यतनीय सत्रस्य शुभां सम्पिति। शुभंकर महोदयः प्रार्थ्यते शान्तिमन्त्रेण। श्रूयते वा? सत्रस्य समाप्तिं विदधाति आं महोदय श्रूयते। इति। आं श्रूयते। ॐ आप्यायन्तु ममाङ्गानि वाक्। ॐ श्रूयते वा? श्रूयते श्रूयते महोदय। ॐ आप्यायन्तु ममाङ्गानि वाक् प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्म उपनिषदं माहं ब्रह्म निराकुर्याम्। मा ब्रह्म निराकरोद निराकरणमस्त्व निराकरणं मे अस्तु। तदात्मनि निरते य उपनिषत्सु धर्मास्ते मयि सन्तु, ते मयि सन्तु। ॐ शान्ति शान्ति शान्तिः। ॐ हरिः ॐ